हमको भी ऐसे खड़ा नहीं रह सकते। एकेचो भयादतः गावो हजिग्निरे तस्मात् जाता जावयः यत्पुरुषं वदतु कविभाव्य कल्पयन् मुखं किमस्य गो बाहु तानि धर्माणि प्रथमान्यासन् देहनागुं महिमानः सजन्ते यत्र पूर्वे सार्ध्या सन्ति देवाः यत्र सम्भूता पृथिवी सार्थ विश्वकर्मणः समवर्तताधि नक्षत्राणि रूपम् अस्ति नव्याक्तम् इष्टं मणिषाण ममं मणिषाण सर्वं मणिषाण तच्छयोरावृणिमये गातुं विज्ञो नातियोज्याम् यास्ते हस्तैषवा पराका भगवो वपा अवदत्तधंसहस्राक्षसते सुधे निशीलशल्यानामुखा शिवो न सुमना भव विद्युज्जनुकपर्दिनो विसंयोपाणवाया क्रन्धयदेवत्पीनापतये नमो नमो कृष्णवीताय धावते सत्त्वनापतये नमः नमः सहमानाय नित्याजनयाय नमो ऊर्व्याय च वस्वन्याय च नमः स्रोतस्याय च द्वितीयाय च नमो ज्येष्ठाय च कनिष्ठाय च नमो पूर्वजाय च परदाय च नमः स्थाम्बराय चरुणाय च नमः शङ्खाय पशुपते च नमो उग्राय च भीमाय च नमो अग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नित्याय च गित्याय च नमो काट्याय च गह्वरेशाय च नमो पण्णाय च पण्णसत्याय च नमः पगरो मानो महातो नमानाध्वकं मानोक्षन्तं नमानोक्षितं दिदिशः सुगन्धमे सुगन्धमे रुद्रन्तमे रुद्रिष्टमे कृत्तन्तमे कृत्तिष्टमे मतिष्टमे समतिष्टमे संजमे मयस्तमे कामस्तमे कामस्तमे सोमनसस्तमे भद्रस्तमे श्रेयसमिन्द्रस्तमे सोमसमिन्द्रस्तमे सवितासमिन्द्रस्तमे सरस्वतीसमिन्द्रस्तमे पुरुषासमिन्द्रस्तमे बृहस्पतिसमिन्द्रस्तमे मित्रस्तमिन्द्रस्तमे वरुणस्तमिन्द्रस्तमे त्वष्टासमिन्द्रस्तमे धातासमिन्द्रस्तमे विष्णुस्तमिन्द्रस्तमे